कटिल्लेका तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तः ददति परमानन्दलहरीम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाप्यामानम्रं कुटिलशशिचूडालमकुटम्। जगत्सूते दाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिनमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्ब्रूलतिकयोः। त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तदा हि त्वत्पादोद्वहन मणिपीठस्य निकटे स्थिता हेते शश्वन् मुकुलितकरोत्तंसमकुटाः। विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्त्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्प्रतिरसौ। जपो जल्पः शिल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणम् असनाद्याहुतिविधिः प्रणामं संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम्। सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपत्यन्ते विश्वे विदिशतमकाद्यादिविशदः कराळं यक्ष्वेळं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा। किरीटं वैरिञ्चं परिहरपुरः कैटबबिधः कठोरे कोटीरे स्खलसि जहि जम्बारिमकुटं प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्यभ्युत्थाने तव परिजनोक्तिर्विजयते। स्वदेहोद्भूताद्भिः गृणिभिरणिमाद्याभिरभितः निषेव्ये नित्ये त्वमहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतः महासंवर्ताग्निः विरचयति नीराजनविधिम्।